प्रणमामि महोदयः। प्रणमामि आचार्य। प्रणमामि महोदय। आरम्भं कुर्मः। आं महोदय, इदानीं निवेदयामि। साहित्यशास्त्रस्य अस्मिन् दशरूपकरहस्य उद्घाटनवर्गे भवद्भ्यः सर्वेभ्यः संस्कृतानुरागिभ्यश्च गुरुभ्यश्च सर्वेभ्यः नमः। अनन्तरं सर्वेषाम् अस्मिन् समूहे स्वागतम्। अस्य वर्गस्य प्रारम्भे अहम् अद्यतनं मङ्गलाचरणं कर्तुं श्रीमन्तं सुनीलकुमारमहोदयं निवेदयामि। एषः महोदयः सम्प्रति स्नातकोत्तरं कृत्वा चत्रा महाविद्यालये चत्रातः शिक्षाशास्त्रिं कुर्वन् अस्ति। नेट् उत्तीर्णाः संस्कृतविषये पुनः एते महोदयाः कृतवन्तः सन्ति। इदानीम् अहं मङ्गलाचरणार्थं महोदयं निवेदयामि। महोदयः। धन्यवादः भ्राता। नमः सर्वेभ्यः। या दृष्टिः सृष्टुराद्य वहति विधिपुटम् या हविर्या च होत्री ये द्वे कालं विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वम् या माहुः सर्वबीज प्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरवतु ताभिरष्टाभिरीसः वस्ताभिरष्टाभिरीसः। आम्, धन्यवादः महोदयः। इदानीम् अस्य दशरूपकरहस्योद्घाटनवर्गस्य प्रारम्भे अद्यतनव्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं प्रार्थयामि। महोदयाः। धन्यवादः। सम्यक् रूपेण मङ्गलाचरणं कृतं, परन्तु मध्ये मध्ये चारणे दोषाः तु भवन्ति। यत्र ह्रस्वस्य उच्चारणं तत्र दीर्घस्य दीर्घे ह्रस्वस्य इत्थं भवति, परन्तु तत्र चिन्ता नैव करणीया। सर्वं सम्यक् बहु सम्यक् रूपेण भवता मङ्गलाचरणं कृतमिति। अस्तु, धन्यवादः। अधुना कहाँ है? एषः यः विषयः अस्ति, अत्रापि एकवारम् अस्माकं पूर्वराष्ट्रपतिः भारतरत्नः प्रणब मुखर्जी महोदयः दिवङ्गतः। तदर्थं वयं किञ्चित् मौनभावेन तस्य आत्मनः शान्त्यर्थं प्रार्थनां कुर्मः। एकनिमेषस्य कृते प्रार्थना भविष्यति। सर्वे मौनभावेन तस्य स्मरणं कुर्युः इति।
ओम शांति शांति शांति। अस्यैव महोदयस्य करकमलयोः अहं राष्ट्रपतिसम्मानं प्राप्तवान् आसम्। 14,द्विसहस्र ख्रीष्टाब्दस्य जनवरी मासस्य 7मे दिनाङ्के। यद्यपि तस्मिन् दिवसे कार्यक्रमः जातः आसीत्, परन्तु प्रतिवर्षं प्रायः अगस्त मासस्य 15 अर्थात् स्वतन्त्रता दिवसे घोषणा जायते, परन्तु अस्मिन् वर्षे अधुना पर्यन्तं नागतमस्ति इति अहं चिन्तयामि। विलम्बः जातः अस्ति अस्मिन् वर्षे। अस्तु, सः अतीव विशिष्टः विद्वान् आसीत्। किञ्चित् कालपर्यन्तं सः प्राध्यापकरूपेण अपि आसीत्। भवतु, एतादृशाः ये जनाः भवन्ति ते निश्चयेन देशस्य किञ्चित् वर्धनं कुर्वन्त्येव। भवतु, संसारः अस्ति, संसारे तु सर्वे आगच्छन्ति गच्छन्ति, पुनश्च मृत्युलोकः अतएव तु कथ्यते। मरणं तु नितान्तम् अनिवार्यमस्ति। भवतु नाम। अधुना रसानां विवेचनं जायमानमस्ति। तत्र बहवः रसाः अस्माभिः विवेचिताः सन्ति। रौद्रस्य विवेचनं जातमासीत्। अधुना अद्य अस्य ग्रन्थस्य समाप्तिः भविष्यति। अग्रे किं भवेत् इति पुनः एकवारम् अन्ते विचारः भविष्यति। अग्रे अस्ति हास्यरसः। विकृता विकृता वेशैरात्मनोऽथ परस्य वा हासः स्यात् परिपोषोऽस्य हास्यस्त्री प्रकृतिः स्मृतः। विकृत अविकृतादि वाग्वेशै आत्मनोऽथ परस्य वा। विकृत आकृति वाग्वेशै। विकृत रूपेण आकृतिः भवेत्, वाणी भवेत्, वेशः भवेत्, धारणं यत् क्रियते सः भवेत्। पुनश्च आत्मनः परस्थः वा। स्वस्य अपि अथवा अन्यस्य, स्वस्य अपि भिन्नरूपेण वस्त्रादिकं धारणं भवेत्, वेशभूषादिकं सर्वम्, अथवा विकृत रूपं निर्माय अथवा कोऽपि अन्यः अपि अस्माकं सम्मुखं तादृशः आगच्छति, इत्थं हास्यं द्विविधं भवति। हासः स्यात् परिपोषस्य हास्यस्त्री प्रकृतिः पुनः। तर्हि इत्थं हास्यद्वयं यद् भवति स्वयं अथवा अन्येन, तर्हि आत्मस्थः परस्थश्च इति रूपेण भवति। पुनः हासः स्यात् परिपोषस्य, अनेन परिपोषः हासस्य भवति, अर्थात् हासः तत्र स्थायी भावरूपेण भवति। इत्थं हास्यस्त्री प्रकृतिः स्मृतः। हास्यस्य त्रयः प्रकृतयः, तिस्रः प्रकृतयः भवति इति उत्तम मध्यम अधम रूपेण इत्थं हास्यं भवति। तत्र अस्य विवेचनं तु उल्लेखः मया पूर्वं कृतः अस्ति यत् हास्यस्य 6 रूपाणि भवन्ति, तस्यैव विवेचनम् अत्र अस्ति। स्मितमिह विकासी नयनं किञ्चित् लक्ष्यद्विदं तु हसितं स्यात् मधुरस्वरं विहसितं सशिराकं त्वमिदमुपहसितम् अपहसितं सहस्राक्षं विक्षिप्ताङ्गं भवत्यति हसितं द्वेद्ये हसिते चैसा ज्येष्ठे मध्येदमे क्रमस्य। इत्थम् अत्र षट् प्रकाराः ये हास्यस्य भवन्ति
तेषां वर्णनम् अत्र अस्ति। तत्र प्रथमः भेदः भवति स्मितम्। तर्हि स्मिते किं भवति? स्मितमिह विकासि नयनं, नयनं विकासितं जायते। मया उक्तमासीत् यत् स्मितं भवति यत्र दन्तपङ्क्तिः न दृश्यते, स एव भावः अत्रापि अस्ति। स्मितमिह विकासि नयनम्। हसितं कीदृशं? किञ्चित् लक्ष्यत् द्विजं तु हसितं स्यात्। द्विजम् अर्थात् किं भवति? कोऽपि कथयिष्यति? द्विज इति शब्दस्य को अर्थः? वारद्वयं यस्य जन्म भवति दन्ताः। यस्य जनेर संस्कार इति अभवत् सः द्विजः। द्विजः अर्थात् द्विवारं यस्य जन्म भवति। तर्हि अण्डजाः अपि द्विजाः कथ्यन्ते। एकवारं गर्भतः जरायुज रूपेण अपना अंडज रूपेण, तर्हि तेपि द्विजा। अत एव पक्षिणः द्विजाः कथ्यन्ते। द्विजानां वारद्वयं जन्म भवति, एकं तु गर्भेण पुनश्च उपनयन संस्कारेण। अत एव द्विजाः तेपि द्विजाः कथ्यन्ते। द्विजः द्विवारं जायते। दन्तपङ्क्तिः या भवति सा एकवारम् आगच्छति, पुनः किञ्चित् कालानन्तरं नश्यति, तदनन्तरं पुनः तत् जायते। अत एव द्विजः अर्थात् दन्तः। तत्र एषः एव विषयः, किञ्चित् लक्ष्यत् द्विजं तु हसितं स्यात्। अर्थात् यत्र दन्तपङ्क्तिः परिलक्षिता जायते तत् हसितं। पुनः मधुरस्वरं विहसितं। विहसितं भवति मधुरस्वरं, मधुरस्वरेण विहसितं भवति। पुनः अग्रे चतुर्थी स्थितिः या भवति तस्यां स्थितौ किं भवति? सशिरः कम्पमिदम् उपहसितं। शिरः कम्पमिदम् उपहसितं। शिरसः कम्पनं, बहु हास्यं यदा आगच्छति शिरः कम्पनं जायते, तत् भवति उपहसितम्। अत एव स्मितं, हसितं, विहसितं, उपहसितम्। अग्रे अस्ति अपहसितं, पंचमम् अस्ति अपहसितं। तर्हि अपहसितं सास्राक्षं, नेत्रयोः अश्रुः अपि आगच्छति। हास्ये इत्थं हास्यं भवति येन नेत्रयोः मध्ये अश्रुधारा प्रवहति। तदा या एषा स्थितिः भवति सा स्थितिः अस्ति अपहसितम् इति। चतुर्थी स्थितिः या भवति तत्र किं भवति? विक्षिप्ताङ्गं भवत्यतिहसितम्। हिन्दीभाषायां कथयामः लोटपोट। तर्हि यदि जनाः लोटपोट कुर्वन्ति, पतन्ति भूमौ अपि, इत्थं हास्यं भवति। परन्तु अतिहास्यं तु वर्जितमस्ति। अतिहास्येनापि मरणं जायते इति कथ्यते। तर्हि इत्थं सप्त प्रकारकाणि हास्यं भवन्ति। स्मितं, हसितं, विहसितं, अपहसितं, उपहसितं, अपहसितं, अतिहसितं। यत्र तत्र एतेषां नामकरणे भेदः अस्ति। भवति पुनः अस्य एतस्मिन् विषये उक्तमस्ति, द्वे द्वे हसिते चैषा ज्येष्ठे मध्ये धमे क्रमशः। ज्येष्ठजनेषु, मध्यम जनेषु, अधम जनेषु। इत्थं
हास्यस्य त्रिविधं रूपं भवति। तर्हि ये उत्कृष्टाः जनाः भवन्ति तेषां मध्ये किं भवति? स्मितं भवति, हसितं च भवति। ये मध्यम कोटिकाः जनाः भवन्ति तेषां विहसितं भवति, उपहसितं च भवति। ये अधम कोटिकाः जनाः भवन्ति ते अपहसितं कुर्वन्ति, अतिहसितं च कुर्वन्ति। इत्थं त्रैविध्यं हास्यस्य भवति। भवतु अग्रे भवामि, बहु नास्ति। निद्रालस्य श्रमग्लानिर्मूर्छाश्च सहचारिणः, अर्थात व्यभिचारिणः। तस्य व्यभिचारी भावाः सन्ति निद्रा, आलस्यं, श्रमः, ग्लानि, मूर्छा। एते व्यभिचारी भावाः हास्यरसे भवन्ति। अस्तु, अग्रे अस्ति अद्भुतरसः। अद्भुतरसः तु अतीव महत्वपूर्णः रसः अस्ति, यत् एतस्मिन् विषये उक्तमस्ति यत् काव्येषु नाटकेषु वा अन्ते अद्भुतरसस्य समावेशः निश्चयेन भवेत्। नाट्येषु तु निश्चयेन अन्ते अद्भुतरसेनैव नाट्ये निर्वहणे भूतम् इत्थम् उक्तमस्ति यत् निर्वहणसन्धौ अन्ते गत्वा अद्भुतरसस्य समावेशः निश्चयेन भवेत्। तर्हि अद्भुतरसः कः? अद्भुतस्य विवेचनम् अस्य साहित्यदर्पणकारः यः अस्ति विश्वनाथः, तस्य पितामहः आसन् नारायणपण्डितः। सः अद्भुतरसस्य वैशिष्ट्यं स्वीकरोति। सर्वत्राप्यद्भुतो रसः इति सः कथयति। अर्थात् अद्भुतरसः एव यदि अस्ति तदा एव काव्यं काव्यं भवति। इत्थं सः अद्भुतरसस्य वैशिष्ट्यं प्रतिपादयति काव्यस्य। अस्तु, तर्हि कः अद्भुतरसः? अतिलोकै पदार्थः स्यात् विस्मयात्मा रसोद्भूतः, कर्मास्य साधुवादासु वेपतु स्वेन गद्गदाः, हर्षावेगधृतिप्राया भवन्ति व्यभिचारिणः। अतिलोकै, अत्यधिक रूपेण लोकै पदार्थः स्यात् अलौकिक रूपेण। यदि पदार्थानां तत्र प्रदर्शनं भवेत्, अलौकिकता भविष्यति, तदा तु विस्मयः भविष्यति, तदा तु अद्भुतता आगमिष्यति। अतएव अतिलोकैः पदार्थैः, अलौकिकैः पदार्थः स्यात् विस्मयात्मा रसोद्भूतः। विस्मयात्मा रसोद्भूतः, एषः अद्भुतः विस्मयात्मा अस्ति। अर्थात् विस्मयः तत्र स्थायी भावः भवति। यदि विस्मय स्थायी भावात्मके अद्भुतरसे अलौकिक पदार्थानां प्रदर्शनं जायते। कर्मास्य साधुवादासु वेपतु स्वेद गद्गदा, हर्षावेगधृतिप्राया भवन्ति व्यभिचारिणः। तत्र किं किं भवति? तत्र कर्म अस्य कर्म, अर्थात् अद्भुतरसस्य कर्म किं किं भवति? तर्हि साधुवादः, अश्रुः, वेपथुः, कल्पः, स्वेदः, गद्गदाः, हर्षः, आवेगः, धृतिप्रायः भवन्ति व्यभिचारिणः। एते सर्वे व्यभिचारी भावरूपेण अद्भुतरसे भवन्ति। साधुवादः, अश्रुः, वेपथुः, स्वेदः, गद्गदाः, हर्षः, आवेगः, धृतिप्रायः भवन्ति व्यभिचारिणः। एते व्यभिचारी रूपेण तत्र भवन्ति। भवतु, तर्हि अद्भुतरसः अभवत्। अधुना अस्ति भयानकरसः। विकृतस्वरसत्त्वादेर् भयभावो भयानकः, सर्वाङ्गवेपथुस्वेद शोषवैवर्ण्य लक्षणः, दैन्य संभ्रम सम्मोहत्, त्रासाधिस्तत्सहोदरः।
भयानकरसः तत्र किं विकृतस्वरसत्त्वादेः सत्त्वादेर्भयभावो भयानकः तत्र भयः यः भवति सः स्थायी भावरूपेण भयानकरसे भयः स्थायी भावरूपेण भवति अत्र विकृतस्वरसत्त्वादेः अत्र स्वरे विकृतता भवति अस्य विभावा सन्ति विकृतस्वरः स्वरे विकृतता आगच्छति यद्विषये वयं कथयामः हिंदी भाषायां गिग्गी बन्ध जाना मुखतः शब्दाः एव न आगच्छन्ति अकस्मात् यदि अस्माकं पार्श्वे बृहत् सर्पः आगच्छति अकस्मात् वयं भीता इत्थं भवामः अकस्मात् यदि सिंहः आगच्छेत् तदा किं भविष्यति तर्हि तत्र विकृतस्वरः भवति तदेव विकृतस्वरः सत्त्वादेः सत्त्वस्य स्थितिः अपि सत्त्व इत्यस्य अभिप्रायः तु बलः अपि भवति बलमपि भवति तर्हि तत्रापि क्षीणता जायते इत्थं सर्वाङ्गवेपथुः सम्पूर्णे अंगे वेपथुः जायते कंपः जायते स्वेदः जायते अकस्मात् स्वेदयुक्तता जायते शोषः जायते कथ्यते हाथ पैर फूल जाता है तर्हि अकस्मात् भयं दृष्ट्वा शोषः जायते वैवर्ण्यं जायते विवर्णभावः जायते मुखे किञ्चित् विवर्णता आगच्छति इत्थम् एते लक्षणानि तस्य सन्ति पुनश्च दैन्य संभ्रम सम्मोह त्रासादि तत्सहोदरः तस्य सहोदररूपेण एते अपि भावाः भवन्ति किं दैन्यं भवति सम्भ्रमः भवति सम्मोहः भवति त्रासः भवति इत्यादयः तत्सहोदराः इति एते भावाः तस्य सहोदररूपेण भवन्ति इत्थं भयानके किं भवति विकृतस्वरः सत्त्वादे सत्त्वस्य स्थितिः अपि भिन्ना जायते अर्थात् मनुष्यस्य या स्थितिः भवति तत्र किञ्चित् परिवर्तनं जायते इत्थं भयभावः यः भवति सः भयानकस्य स्थायी भावरूपेण भवति तत्र अनेके भावाः भवन्ति एकस्मिन् विषये उक्तम् अस्ति यत् सर्वाङ्गवेपथुः सम्पूर्णे शरीरे वेपथुः कम्पः जायते स्वेदः जायते शोषः जायते शुष्कता मुखं शुष्कं जायते अकस्मात् मुखतः स्वरः एव नागच्छति तत्र यत् उच्यते ग्लैण्ड् मध्ये स्रावः भवति परन्तु तस्मिन् समये स्रावः एव न भवति सर्वदैव अस्माकं मुखं क्लिन्नं भवति परन्तु तस्मिन् समये किं भवति मुखं परिशुष्यति मुखे शोषः जायते तर्हि शोषः वैवर्ण्य विवर्णता जायते इत्थम् एतानि लक्षणानि अस्य भवन्ति भयानकस्य तस्मिन् समये दैन्यभावः भवति दीनता सम्भ्रमः भवति हड़बड़ाहट इति सम्मोहः भवति त्रासः भवति इत्थम् एते सहोदररूपेण भावाः तत्र जायन्ते इत्थं भयानकरसस्य प्रतिपादनम् अभवत् शीघ्रतायामेव कुर्मः तथा धर्मः अस्तु अन्तिमः अस्ति कारुण्यरसः
करुणस्यैव धनञ्जय अन्तिमतया विवेचनं कृतवान् अस्ति। तत्र अस्ति इष्टनाशाद् अनिष्टाप्तौ शोकात्मा करुणोऽन्तम् निःश्वासोच्छ्वास रुदितस्तंभ प्रलपितादयः स्वापास्मार दैन्यादि मरणालस्य संभ्रमा विषाद जगतोन्माद चिंताद्या व्यभिचारिणः। करुणे रसे शोकात्मा शोकः तस्य आत्मा, अर्थात शोकः तस्य आत्मवत् भावः विराजते तर्हि शोके भवति किम्? एतदर्थमेव उक्तमस्ति इष्टनाशः अनिष्टप्राप्तिः। तर्हि शोकः द्विविधः, इष्टस्य नाशः अथवा अनिष्टवस्तुनः प्राप्तिः। इष्टनाशः अर्थात अस्माकं यदि कोऽपि आत्मीयः अस्ति तस्य यदि मृत्युः भवति तर्हि इष्टनाशः। अनिष्टस्य प्राप्तिः यद् वस्तु वयं प्राप्तुं नेच्छामः परन्तु गले आगतम्, अनेनापि दुःखं भवति, अनेनापि शोकः भवति। एतस्मिन्नेव विषये रामचरितमानसे तुलसीदासेन उक्तमस्ति बिछुरत एक प्राण हरने ही मिलत एक दारुण दुख दे। यदा एकस्य मृत्यु जायते बिछुरत एक प्राण हरने प्राणान्तकं कष्टं भवति। यदि अस्माकं कोऽपि आत्मीय मृत्युं प्राप्नोति तदा प्रतीयते यत् मम एव प्राणः गतः, परन्तु अन्यत् किं भवति, मिलत एक दारुण दुख दे। यदा अनिष्टेन संयोगः भवति सः तु दारुण दुःखं ददाति। यावत् पर्यन्तं जीवनं भविष्यति तावत् पर्यन्तं सः दुःखं दास्यति। अजातमृतमूर्खाणाम् एकस्मिन् दिवसे उक्तम् आसीत् मया, अजातमृतमूर्खाणां वरमद्य उदचान्तिमः सकृत् दुःखकरावाद्यो वन्तुमस्तु पदे पदे। अजातः मृतः मूर्खस्य विविधा पुत्राः भवन्ति। एकः जन्म स्वीकृत्य मृतः भवति, परन्तु यह जन्म स्वीकृत्य मूर्खः जातः सः तु पगे पगे दुःखं ददाति, आजीवनं तेन दुःखम् आगच्छति। तर्हि तत्र किमस्ति? अनिष्टस्य प्राप्तिः। तर्हि इष्टस्य नाशः तेन यदा कदापि दुःखं भवति, परन्तु अनिष्टस्य प्राप्तौ सर्वदैव दुःखं भवति। यदि वयं कोरोना पीडिताः सम्प्रति भवामः तर्हि अनिष्टस्य प्राप्तौ किं भविष्यति? यावत् पर्यन्तं तत् स्थास्यति तावत् पर्यन्तं कष्टमेव कष्टम्। इत्थम् एतादृशाः रोगाः यदि भवन्ति तदा ते कीदृशाः सन्ति? अनिष्टस्य प्राप्तिः। तर्हि इष्टस्य नाशः अनिष्टस्य प्राप्तिश्च द्विविधं
भवति दुःखं द्विधा शोकः भवति इत्थं शोकात्मकः करुणरसः भवति। प्रिय वियोगः अप्रिय संयोगश्च दुःखम्। दुःखस्य परिभाषा अस्ति प्रिय वियोगः अप्रिय संयोगश्च। तर्हि उभयत्र कष्टं भवति, तर्हि उभयत्रापि शोकात्मकता भवति। सः शोकात्मकः करुणरसः भवति। इत्थं शोकः करुणस्य स्थायी भावः। अग्रे अस्ति निःश्वासोच्छ्वास रुदित स्तंभ प्रणपितादयः इति अनुभावः भवति। निःश्वासः उच्छ्वासः रुदितं स्तंभः इदम् अतीव कठिनं भवति। यदा कदापि इत्थं भवति यत् कस्यापि अतीव प्रियः मृतः, तस्मिन् समये तस्य स्थितिः एतादृशी अपि जायते यत् सः न हास्यं करोति न रोदनं करोति। इदमपि उचितं नास्ति। स्तम्भभावः यः अस्ति सः तु अधिकः कठिनः। अतएव रोदनं बहु महत्वपूर्णं भवति। रोदनेन ग्लानिः गच्छति, परन्तु यदि रोदनं न भवति तदा किं भवति? स्तम्भभावः भवति। स्तम्भभावः अधिकः कठिनः अस्ति। एतादृशाः अपि जनाः भवन्ति ये अतीव प्रियस्य मरणानन्तरम् इत्थं जायन्ते यत् ते रोदनमपि न कुर्वन्ति। सः भावः अधिकः कठिनः अस्ति। तस्यैव अत्र अस्ति स्तम्भ प्रणपितादयः। प्रलापः तु प्रमुखाः एव सन्ति। तथैव स्वाप अपस्मार दैन्य। स्वापः स्वप्ने, अपस्मारः अर्थात बहु किंचित रोदनादिकं भवति। पुनः दैन्यम् आदि अर्थात व्याधि, मरणम् आलस्यं संभ्रमः, विषादः, जडता, उन्मादः, चिंता इत्यादयः व्यभिचारी भावाः तत्र भवन्ति। अर्थात पूर्वम् अनुभावाः उक्ताः सन्ति, तदनन्तरं व्यभिचारी भावरूपेण एते विषयाः आगच्छन्ति। पुनः एकवारं पश्यामः। इष्टनाशाद् अनिष्टाप्तम्, इष्टस्य नाशः अनिष्टस्य प्राप्तिः च शोकात्मा कर्मो रसः। शोकम् एव स्थायी भावरूपेण करुणरसः जायते। तस्मिन् समये अनुभावरूपेण निःश्वासः उच्छ्वासः रुदितः स्तम्भः प्रलापादयः भवन्ति। पुनश्च व्यभिचारी भावरूपेण तत्र स्वाप अपस्मारः दैन्यम् आदि मरणम् आलस्यं संभ्रमः विषादः जडता उन्मादः चिंता इत्याद्याः एते व्यभिचारिणः करुणरसे जायन्ते। भवतु नाम इत्थं रसानां विवेचनं जातम्। अधुना अग्रे अस्ति प्रीतिभक्त्यादयो भावा मृगयाक्षादयो रसाः हर्षोत्साहादिषु स्पष्टम् अंतर्भावान्न कीर्तिताः। अत्र अस्याः कारिकायाः आवश्यकता नासीत्, परन्तु धनञ्जय दत्तमस्ति। किमस्ति? प्रीतिभक्त्यादयो भावाः
मृगयाख्यादयो रसा प्रीति भक्ति इत्यादयः भावाः पुनश्च मृगया अक्ष द्यूतक्रीडा आदयः रसा कथम ऐसा कथयति यत् मृगया रसा भविष्यति द्यूतक्रीडा रसा भविष्यति अतएव अहं यत् अस्य आवश्यकता नास्ति भवति परन्तु प्रीति भक्त्यादयः भावाः मृगयाख्यादयो रसाः हर्षोत्साहादिषु स्पष्टम् अंतर्भावात् न कीर्तिता एते तु सर्वे हर्ष उत्साहादिषु एतेषां समाहारः भविष्यति अतएव इदं स्पष्टमस्ति अतएव अंतर्भावात् न कीर्तिता तेषाम् अंतर्भावः भवति अतएव भिन्नतया मया कीर्तिताः न सन्ति एते रसाः न भवन्ति एते सर्वे तु अन्येषु रसेषु मध्ये एव समाहिताः भविष्यन्ति अतएव तेषां परिगणनं मया भिन्नतया नैव कृतमस्ति प्रीतिभक्त्यादयो भावा मृगयाख्यादयो रसा हर्षोत्साहादिषु स्पष्टम् अंतर्भावान् न कीर्तिता एते अंतर्भूता भविष्यन्ति अन्येषु रसेषु मध्ये अतएव मया कीर्तिताः न सन्ति अग्रे अस्ति सत्त्रिंशत् भूषणादीनि सामादीन्येकविंशति लक्ष्य संध्यन्तराख्यानि सालंकारेषु तेषु च सत्त्रिंशत् भूषणादीनि पुनश्च सामादीन्येकविंशति साम इत्यादि रूपेण एकविंशति साम आदयः सत्त्रिंशत् भूषणादयः अलङ्कारादयः वस्तुतः एतेषां विवेचनं नाट्यशास्त्रे अस्ति पुनश्च साहित्यदर्पणे अपि अस्ति सत्त्रिंशत् नाट्यालङ्कारः अहं यथा स्मरामि 32 लक्षणानि नाट्यलक्षणानि तेषां विवेचनं तेषां नाम अन्येन न दत्तमस्ति धनञ्जयेन परन्तु 32 लक्षणानि अपि भवन्ति 37 अलङ्काराः भवन्ति पुनश्च सामादीनि एकविंशति साम इत्यादयः एकविंशतिः तेषामपि परिगणनं भवति लक्ष्य संध्यन्तराख्यानि सालङ्कारेषु तेषु च लक्ष्यभूतानि संध्यन्तराख्यानि संध्यन्तराणि एतानि सालङ्कारेषु तेषु च एतेषां विवेचनं सालङ्कारेषु अलङ्कारेषु भवितुमर्हन्ति अतएव तेषामपि विवेचनं मया न कृतमस्ति वस्तुतः अनेन तु न कृतमस्ति परन्तु मया स्वकीय मुद्राराक्षसस्य विवेचने एतेषां विवेचनं मया कृतमस्ति तत्र केन प्रकारेण मुद्राराक्षसे 37 अलङ्काराः नाट्यालङ्काराः अलङ्काराः न एते सन्ति नाट्यालङ्काराः एतेषां विवेचनं भरतेन कृतमस्ति साहित्यदर्पणे अपि अस्ति इत्येवमेव 32 लक्षणानि भवन्ति नाट्यलक्षणानि एतेषां विवेचनं मया स्वकीये मुद्राराक्षसस्य परिशीलने विहितमस्ति इत्थमेव 21 सामादीनि भवन्ति एतानि सर्वाणि लक्ष्यसन्ध्यन्तराख्यानि लक्ष्यरूपेण प्रतिपाद्यरूपेण सन्ध्यन्तराख्यानि सन्ध्यन्तरनामानि सालङ्कारेषु तेषु च एतेषाम् अलङ्कारेष्वेव सन्धिष्वेव एतेषां सर्वेषां समाहारः भविष्यति अतएव एतेषां विवेचनं मया न कृतमस्ति इति धनञ्जयः प्रतिपादयति इत्थं दशरूपकं तु समाप्तं परन्तु अन्ते सः कथयति रम्यं जुगुप्सितमुदारमथापि नीचम् उग्रं प्रसादिगानं
विकृतं च वस्तु यद्वाप्य वस्तु कविभावक भाव भाव्यमानं तन्नास्ति यन्न रसभावमुपैति लोके। रम्यं जुगुप्सितम् उदारम् अथापि नीचम् उग्रं प्रसादपूर्वकं गहनं विकृतं च वस्तु एतानि सर्वाणि वस्तूनि भवन्ति। यद्वाप्य वस्तु यत् अवाप्य वस्तु यत् व्याप्य वस्तु यत् व्याप्य वस्तु अस्ति व्याप्यं वस्तु अस्ति कविभावक भाव्यमानं कविनः नहीं कवेः अन्तः भाव्यमानः ये भावा भवन्ति ते कवेः मनसि ते विराजन्ते सर्वेषां विवेचनं कर्तुं कोऽपि न प्रभवति। कथ्यते जहाँ न जाए रवि तहाँ जाए कवि। तर्हि कवयः किं चिन्तयिष्यन्ति एतस्य विवेचनं कर्तुं कुत्रापि न सम्भवः अस्ति। तस्यैव विवेचनं तस्यैव वर्णनं यथा करोति तन्नास्ति यन्न रसभावमुपैति लोके। तत्सर्वं नास्ति यत् लोके भवति तेषां सर्वेषां विवेचनं कर्तुं नैव शक्यते। परन्तु एते सर्वे भावा यदा काव्यरूपेण परिणताः भवन्ति ते आस्वादयोग्याः जायन्ते एव। कविः केन प्रकारेण तेषां विवेचनं करोति। अन्तिमे उक्तमस्ति विष्णोः सुतेनापि धनञ्जयेन विद्वन्मनोरागनिबद्धहेतु आविष्कृतं मुञ्जमहीश गोष्ठी वैदग्ध्यभाज दशरूपमेतम् इदं दशरूपकम् अनेन धनञ्जयेन यः विष्णोः सुतः अस्ति तेन विद्यन्मनोरागनिबद्धहेतु विदुषां आनन्दार्थम् आविष्कृतं तत्र स्थापितं मुञ्जमहीशगोष्ठी मध्ये मुञ्ज नामकः यः नदी अस्ति तस्य गोष्ठी मध्ये इदं दशरूपकं धनञ्जयेन प्रतिपादितं प्रतिपादयति साधिकति। अनेन प्रकारेण इदं दशरूपकं समाप्तम्। अत्र एकस्य राज्ञः नाम आगच्छति मुञ्जः विषये मया कदापि कथा उक्ता अस्ति। मुञ्जः यः आसीत् सः भोजराजस्य राज्ञः भोजस्य पितृव्यः आसीत्। यदा भोजः बालकः एव आसीत् तस्मिन्नेव समये भोजस्य पिता मुञ्जं स्वानुजं राज्यासने उपवेश्य तस्य क्रोडे भोजं दत्तवान् आसीत्। अर्थात् भवतः अनन्तरम् एषः एव राजा भविष्यति। परन्तु तस्य मनसि पापः आगतः आसीत्। एतस्मिन् विषये मया कथा उक्ता अस्ति। परन्तु पुनः तस्य उत्पादनं नैव करिष्यामि। इत्थम् अत्र दशरूपकम् अस्माभिः समाप्तम्। अग्रे किं भविष्यति एषः विषयः पुनः भवतां सम्मुखमस्ति। महोदयः अत्र करुणरसस्य व्यभिचारी भावमध्ये एकः अस्ति तत्र लिखितम् आधि। तर्हि आधि स एव आधिः अस्ति वा व्याधिः अस्ति? आधि एव व्याधिः। वि उपसर्गः कृते आधि एव व्याधिः इति भवति। व्याधि शब्दस्य उल्लेखः अधिकः भवति। आधि अपि पर्यायवाची। किन्तु महोदय दर्शने मया केनापि श्रुतं यत्
आधे इति स्वयमेव यत् शरीरे किमपि जायते दुःखरूपेण वा तत् आधेः पुनः व्याख्या भिन्न-भिन्न-रूपेण सन्ति, परन्तु अत्र आदिशब्दस्य उल्लेखः यः अस्ति सः भिन्नरूपेण नास्ति। व्याधि इत्यस्यैव प्रतिपादकः आदिशब्दः अस्ति। तत्र प्रतिपादनमस्ति यत् आधयः भिन्नाः भवन्ति, व्याधयश्च भिन्नाः। परन्तु अत्र भिन्नता नास्ति। अत्र आदि अर्थात् व्याधि। अस्तु महोदय, पुनः अग्रे अत्र रसानां समाप्ते कृते सति अनन्तरं यत् धनञ्जयेन उक्तमस्ति प्रीतिभक्त्यादयो भावा मृगयाक्षादयो रसाः इति, तर्हि एते सर्वे अपि रसाः भवितुमर्हन्ति किन्तु मुख्यरूपेण न सन्ति इति अनेन उक्तं। किन्तु अहं चिन्तयामि यत् इदानीं हिन्दीभाषायां येषां रसानां उल्लेखः भवति यत् इतोपि भक्ति वात्सल्य इत्यादिकं सर्वं भवति, तर्हि चेत् किम् एतेषां प्रारम्भः तस्मात् कालादेव अस्ति वा? द नंबर ऑफ प्रसाद इति यत् पुस्तकम् अस्ति वी राघवन महोदयस्य, तत्र तु एतेषां रसानां विवेचनमस्त्येव। मया अपि एकः रसविषये लेखः लिखितः अस्ति। तत्र यथा अहं स्मरामि 28 रसानाम् अहमपि उल्लेखं कृतवान् अस्मि। अहं न कृतवान् अस्मि, अपितु शास्त्रेषु 28 रसानां विवेचनम् अस्ति। तत्र प्रीतिरसः अपि अस्ति, भक्तिरसः अपि अस्ति, इत्थम् अनेके रसाः सन्ति। परन्तु अत्र एषः लिखितवान् अस्ति मृगया अक्ष इति रसः। मम मनसि एषः विषयः नागच्छति यत् सः कथयति। प्रीति भक्ति इत्यादयः तु भवन्ति, एतेषां विवेचनं तु शास्त्रेषु अस्ति। परन्तु मृगया रसः भविष्यति, द्यूतक्रीडा रसः भविष्यति। अत्र स्पष्टता अभवत्? आम् आं महोदय, मम प्रश्नः एव आसीत् यत् येषां रसानाम् इदानीम् उल्लेखः हिन्द्यां भवति तेषां किं चिन्तनं तस्मात् कालादेव भवति इति। पूर्वम् आसीत्, पूर्वमपि आसीत्। आम् आं महोदय, मया एकः निबन्धः लिखितः अस्ति यत्र 28 रसानां यथा अहं स्मरामि तत्र 28 रसानाम् उल्लेखम् अहं कृतवान् अस्मि। शास्त्रानुसारं शास्त्र ग्रन्थान् विविधेषु शास्त्रेषु एतेषां विवेचनम् अस्ति। आं महोदय, अभवत् इदानीं। परन्तु एका अन्या अपि वार्ता अस्ति यत् इत्थं जनानां शनैः शनैः ह्रासः जायते, परन्तु अहं तु तथैव वदामि। तर्हि कथं भविष्यति? जनाः न भविष्यन्ति, पूर्वम् अनेके जनाः भवन्ति स्म, अर्थात् तत्र मम विवेचने कश्चित् दोषः अस्ति, अथवा अहम् इदमपि कथयामि यत् अधुना इदं तु निःशुल्कम् अस्ति। यदि शुल्कसहितं भवेत् तदा केचन आगच्छन्ति। अत एव अस्माकं सम्यक् रूपेण भवान् उपस्थापनं करोति। भवती तु कथयति, परन्तु कथं जनाः शनैः शनैः पलायन्ते? तेषां मनसि अथवा इदमपि भवति यत् ते विद्वांसः सन्ति, ते चिन्तयन्ति यत् अहं तु सर्वं जानाम्येव। एषः महोदय इदानीं विद्यालये महाविद्यालये प्रचलति, नामाङ्कन प्रक्रिया अपि प्रचलति, तस्मात् अपि जनाः इतः ततः। परन्तु पञ्चवादनतः भवति, अत एव तु कृतमस्ति यत् पञ्चवादनतः भवेत्। पञ्चवादने कुत्र कार्यं भवति भो?
विद्यालयतः इतः ततः भवान् गच्छति, कोऽपि आपणकं गच्छति, कोऽपि बहु सम्यक् कार्यक्रमः अस्ति, परन्तु कक्षाया तु बहु सम्यक् भवति। कक्षाया तु कोऽपि दोषः नास्ति। अस्मिन् कक्षाया सर्वेषां कृते बहु मूल्यवान् अस्ति। तो निश्चित रूपेण मधुलिका वर्मा अस्ति, भारती द्विवेदी अस्ति, सीमा नंदा अस्ति, सीमा केसरी, पुनश्च पप्पू कुमार अस्ति, रामचल यादव अस्ति, भवान अस्ति, इत्थं ये सन्ति ते तु सर्वदैव भवन्ति, तेषां कार्यं न भवति किम्? भवतु एतदर्थमेव तु अहं कार्यं तु चिन्तयामि भवति, यत् भवेत्, अहमेव बहु रुचिमस्ति। पुनश्च सितंबर मास पर्यन्तमेव अधिकाधिकं भवितुमर्हति, यतोहि सितंबर मासस्यान्ते मॉरिशस देशे यः अस्माकं कार्यक्रमः अस्ति तत्र सत्रम् अधुना नास्ति, सत्रस्य आरम्भः ते उक्तवन्तः सन्ति यत् सितंबर मासस्य 28तः भविष्यति, अत एव तदनन्तरं तु अहं तत्र संयुक्तः भविष्यामि, अत एव एषः कार्यक्रमः तु स्थगितः एव भविष्यति इति अहं चिन्तयामि। अग्रे किं भवति पश्यामि। तर्हि अग्रे अधुना तो पंचदश दिनं तो चलिष्यते न महोदय। भवतु अधुना तु सितंबर मास पर्यन्तं भवितुमर्हति। भवेत् महोदय, अति उत्तमम्। अधुना चलन् अस्ति। महोदयः पूर्वम् एव विनोबा भावे विश्वविद्यालयस्य संकायाध्यक्षाणां डॉक्टर ताराकान्त शुक्ल महोदयानां शान्तरस विषये विवेचनं करणीयम् अस्ति इति निवेदनमपि अस्ति। अहं निवेदयामि, पुनः पूर्वमपि उक्तमासीत्, अतः यदि भवितुमर्हति चेत् श्वः आरभ्य एकस्मिन् दिने यदि सः स्वीकुर्यात् तर्हि श्वः तस्य भवेत्। अहं तु इदमपि उक्तवान् आसम् यत् ये सम्प्रदायाः षट् सम्प्रदायाः सन्ति, नै चत्वारः सम्प्रदायाः सन्ति रसनिष्पत्तिदृष्ट्या, तेषां प्रतिपादनं सः सम्यक् रूपेण करोति तदपि भवेत्, परन्तु भवन्तः कथयिष्यन्ति तदा तु भविष्यति। आं महोदयः, अद्य निवेदयामि महोदय। नहीं, सर्वेषां मनसि यदि भावः ऐसा भवेत् तदा तदनन्तरं महोदय तदनन्तरं साङ्ख्यकारिका इति भविष्यति इति पूर्वं निर्णयः जातः आसीत्, किन्तु ततः पूर्वम् एकस्मिन् वा द्वस्मिन् दिने शान्तरसः भवेत् इति। शान्तरसस्य कृते एकः दिवसः एव पर्याप्तः अस्ति, पुनश्च निष्पत्तिदृष्ट्या अपि एकः दिवसः पर्याप्तः। चिन्तयन्तु शान्तरसे बहुविवेचनीयं नास्ति। रसस्य सम्प्रदायानां विवेचनं भवितुं शक्नोति, विभावादीनां विवेचनं भवितुं शक्नोति, केन प्रकारेण रसनिष्पत्तिः भवति तस्य विवेचनं भवितुं शक्नोति। यदि इच्छा स्यात् आं महोदय, भवेत् अत्र रसस्य कक्षा एकं वा द्वयं सः भविष्यति। आं महोदय, सः भवेत्। आं महोदय, श्वः एव भवेत्, तर्हि सम्यक् भविष्यति। मधुलिका जी किञ्चित् वक्तुम् इच्छति किम्? विचारणीयः अस्ति, किं भवेत्, साङ्ख्यकारिका भवेत्।
तर्हि साङ्ख्यकारिका भवेत् इति भवतु तर्हि साङ्ख्यकारिका एव भवेत्। किन्तु आं भवेत्। पुनः दर्शनशास्त्रं भवतु तर्हि अस्य परिवर्तनं पुनः साहित्यशास्त्रमिति समूहः न भविष्यति, पुनः दर्शनशास्त्रम् इति पुनः समूहः दर्शनशास्त्रं भविष्यति किं भो पप्पुकुमारः? आं महोदय, तत्र परिवर्तनं करिष्यामि। नाम इति तत्र यत् चित्रितमस्ति महोदय भाति महोदय किं कथयति? अहं तु कथयामि प्रणामामि महोदय। अहं तु कथयामि अर्थसङ्ग्रह इति विचारणीय। अर्थसङ्ग्रह बहु क्लिष्टः ग्रन्थः अस्ति। कथयति किम्? तर्कसङ्ग्रह तर्कभाषा अपि अर्थसङ्ग्रह इति बहु क्लिष्टः ग्रन्थः अस्ति। एतस्मिन् कारणेन अहम् इच्छामि अर्थसङ्ग्रह व्याख्यायां भवति तर्हि अहं बहुत साहित्यशास्त्रे यः भावः भवेत्, अधिकाधिकाः जनाः यम् इच्छन्ति सः एव ग्रन्थः भविष्यति। उपयोगिरूपेण साङ्ख्यकारिका अधिका उपयोगी अस्ति। पुनश्च तर्कभाषा तर्कसङ्ग्रह इत्यादिकम् अर्थसङ्ग्रहस्यापि महत्त्वम् अस्ति, परन्तु तथा महत्त्वं नास्ति यथा साङ्ख्यकारिकायाः अस्ति अथवा तर्कसङ्ग्रह तर्कभाषायाः अस्ति। किन्तु स्नातकोत्तरे पाठ्यक्रमे अर्थसङ्ग्रह छात्राणां मस्तिष्के न आयाति, सरलता रूपेण न आयाति। अत्र रांची विश्वविद्यालये स्नातकोत्तर विभागे एकस्मिन् दिवसे मम विस्तरेण अर्थसङ्ग्रह विषये वर्गः आसीत्। तत्र शिक्षकाः अपि सर्वे सम्भवतः मधुरिका महोदया अपि आसीदेव। तत्र अर्थसङ्ग्रह विषये मया प्रतिपादनं कृतम् आसीत्। अर्थसङ्ग्रहः अपि भवितुमर्हति, परन्तु सर्वेषां भारती महोदया किं कथयति, मधुलिका वर्मा किं कथयति? महोदय, पूर्वं साङ्ख्यकारिका अनन्तरं अर्थसङ्ग्रहः। पूरा सिलेबस कंप्लीट करना है। किम् अभवत्? नया कः अभवत्? कोऽपि भवेत् महोदय। अरे पूर्वम् एकः तु भविष्यति, द्वावपि कथं भविष्यतः एकवारम्। अस्तु साङ्ख्यकारिका एव भवेत्। मधुलिका जी उक्तवती आं भवेत्। साङ्ख्यकारिका तु विना जानामि। आमाम् आमाम्। अग्रे यदा समयः भविष्यति तदा तर्कसङ्ग्रह अर्थसङ्ग्रह अपि भविष्यति। गुरुदक्षिणा अपि भविष्यति। गुरुदक्षिणा अपि भविष्यति। एतदेव अस्ति, निःशुल्क पाठनं भवति, अत एव संख्या न्यूनं जायते। सर्वे भवन्तु, अधिकाधिकाः जनाः भवन्तु, बहु अधिकाः न भवन्तु। अधिकाधिकं 20 जनाः भवेयुः। तत्र अधिकं भवति तदपि उचितं न भवति। तदेव, परन्तु 10तः अधिकाः भवेयुः।
भवतु पप्पू महोदय आं महोदय शान्तिमन्त्रार्थं निवेदयामि। श्रीमन्तं परिवर्तनं कृत्वा श्रीमान् सुनील कुमार महोदय। आं महोदय, तत्र अहं यत्र लिखितम् अस्ति तत्र परिवर्तयामि पुनः, किन्तु महोदय श्वः सान्द्रस्य विषये एकस्मिन् दिने भविष्यति वा न? श्वः केवलं, श्वः अनन्तरं परश्वः आरभ्य साङ्ख्यकारिकायाः कक्षा वर्गः भवेत्। ताराकान्त महोदय अस्ति वा न? आम्, ते सन्ति। तैः उक्तम् अस्ति यत् श्वः एव भवेत् इति अत्रैव। आम्। किं महोदय? ताराकान्त शुक्ल महोदयस्य वर्गं श्वः चलति? अस्तु, भविष्यामि। अहं भविष्यामि। आम्। श्वः यदि पश्यामः, यदि तस्य एकदिवसे स्वस्य दिनद्वयं दिनद्वयम्। अस्तु अस्तु। भवतु तर्हि अद्य मङ्गलवासरः अस्ति, बुधवासर बृहस्पतिवासर पठितं, शुक्रवासरतः साङ्ख्यकारिका। आम्। आं महोदय। भवतु शान्तिपाठं करोतु। तर्हि आम् अत्र परिवर्तनं न भविष्यति। आं, दिनद्वयानन्तरमेव करिष्यामि। आं, श्रीमान् सुनील कुमार महोदयः ते सः गतः, इदानीं करिष्यामि महोदय अहमेव। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यः नमो नमः। मिलामः। नमस्कार महोदय। नमो नमः। नमामि महोदय। नमामि महोदय। पप्पू महोदय। आं महोदय वदतु। हरि ओम्। आं वदतु। सीमा महोदयाया दूरवाणी संख्या मम वाट्सप् मध्ये अथवा एतावत् वार्ता कृत्वा एव मह्यं दास्यते किम्? अहं सीमा महोदयायाः अहं पश्यामि, दास्यामि। आसीत्, किन्तु मम दूरवाण्या परिवर्तनम् अभवत्, तस्मात् कारणात् तस्याः संख्या नास्ति। ओ, अहं प्रेषयिष्यामि इदानीं, भवतः वाट्सप् मध्ये प्रेषयामि। सीमा महोदय वाट्सप् समूहे अस्ति, ततः अपि स्वीकर्तुं शक्नोति भवान्। किन्तु तस्य प्रतिमा समूहे न प्रतिमा नास्ति, आगच्छति, नाम लिखितमस्ति, संशयः भवति। अहं पश्यामि, तत्र दृष्ट्वा अहं प्रेषयामि। आं महोदय, एतावत् वयं योजनाबद्ध तरीकया कोऽपि यः काठिन्य विषयः अस्ति, तद्विषये एतावत् आयोजनं कृत्वा वयं पठामः। अस्माकमपि पठनार्थमेव सहजं भविष्यति। भवान् सुष्ठु विचित्य तर्हि किमस्ति न, दुर्भाग्यम् अस्ति, अत्र पठन्ति एव न जनाः। पश्यतु कति जनाः आगच्छन्ति, न आगच्छन्ति, अतः किं वक्तव्यम्? अधुना बहवः जनाः न इच्छन्ति ज्ञातुं संस्कृतं, साक्षात् ज्ञानार्थं पठितुं इच्छन्ति। चलतु, किं करिष्यति, न पठिष्यन्ति चेत् यः भविष्यति सः भविष्यति, तस्य कृते एव भविष्यति। अहमपि भविष्यामि। भवान् तु भवति इदानीं। अस्तु तर्हि। अस्तु। आम्, अस्तु महोदय, नमस्कारः। नमस्कारः। नमो नमः। करण उतने करो पड़ते ना, 75 रुपया भर देनी है।